नमो नमः। प्रियविद्यार्थिनः भवतां समेषां भूयोऽपि अस्यां कक्षायां हार्दं स्वागतं। भवन्तः सर्वे कथं सन्ति? कुशलिनः? अस्तु, आगच्छन्तु। वयम् अग्रे पठामः। अजन्तपुल्लिङ्गप्रकरणस्य पञ्चमं भागम् अद्य वयं पठामः। सूत्रमस्ति बहुवचने झल्येत्। बहुवचने झल्येत्। पदच्छेदः एवमस्ति, बहुवचने झलि एत्। पदच्छेदेनापि अर्थः स्पष्टः एव। तथापि वृत्तिं पठामः। झलादौ बहुवचने सुप्यतोऽङ्गस्यैकारः। अर्थात् झलादौ बहुवचने सुप्यतः अङ्गस्य ऐकारः, अङ्गस्य एकारः, अर्थात् अङ्गस्य अर्थात् शब्दस्य अन्तिमः वर्णः यः अस्ति तस्य स्थाने ए आदेशः अनेन सूत्रेण भवति। परं कदा भवति? यदि अङ्गात् परं यः प्रत्ययः अस्ति सः प्रत्ययः झलादि वर्तते। अदन्तङ्गात् परे सुपप्रत्ययः अर्थात् स्वादिषु कश्चित् प्रत्ययः अस्ति। स च प्रत्ययः यदि झलादि अस्ति अर्थात् तस्य प्रत्ययस्य प्रथमः वर्णः झलप्रत्याहारस्य कश्चिद् वर्णः अस्ति। पुनश्च सः प्रत्ययः बहुवचनस्य प्रत्ययः अपि स्यात्। यदि स्थितिद्वयमपि एकत्र एव समुपस्थिता जायते तर्हि तत्र अङ्गस्य अकारस्य स्थाने एकारः अनेन सूत्रेण भवति। सिद्धिः अस्ति रामेभ्यः। अग्रे वृत्तौ लिखितमस्ति सुपि किम्, अर्थात् अत्र सुपि इत्यस्य वृत्तौ प्रयोगः कथं? तु उत्तरमस्ति यदि सुपि इत्यस्य प्रयोगः अत्र न भविष्यत् तर्हि पचध्वम् इत्यत्र तिङ्प्रत्यये परे अपि अकारस्य स्थाने एकारः अनेन सूत्रेण अभविष्यत्। तो अनियमस्य स्थितिः अपि समुपजायते। अतः केवलं स्वादिषु कस्यचित् प्रत्ययस्य परे एव इदं सूत्रं कार्यं करोति। अत एव सुपि इत्यस्य अनुवृत्तिः अत्र आगच्छति। अधुना सिद्धिं पठामः। अवगतवन्तः भवन्तः? अतीव कठिनमपि नास्ति। रामेभ्यः सिद्धौ अस्य सूत्रस्य प्रयोगः भवति। आगच्छन्तु पठामः। रामेभ्यः। रामशब्दस्य सर्वतो प्राक् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिकसंज्ञायां तदनन्तरं स्वौजस् इत्यनेन सूत्रेण चतुर्थ्याः बहुवचनस्य विवक्षायां भ्यस् प्रत्यये कृते रामधन भ्यस् इति स्थितौ बहुवचने झल्येत् इति सूत्रेण रामस्य अकारस्य स्थाने एकारे कृते। कथमत्र? यतोहि रामशब्दात् अदन्त अङ्गात् परे भ्यस् प्रत्ययः अस्ति। स च भ्यस् प्रत्ययः झलादि अस्ति। झलप्रत्याहारस्य वर्णः भकारः अत्र प्रथमवर्णः, अतः झलादि। पुनश्च भ्यस् प्रत्ययः सुप् अपि अस्ति, अर्थात् स्वादिषु एकः अस्ति। अत एव राम इत्यस्य अकारस्य स्थाने बहुवचने झल्येत् इति सूत्रेण एकारे कृते रामे भ्यस् इति स्थितौ सकारस्य ऋत्वे विसर्गे च कृते रामेभ्यः इति रूपं सिद्धम्। केवलमत्र बहुवचने झल्येत् सूत्रम् एव नूतनमस्ति। अन्यत् कार्यं तु सर्वं पूर्ववदेव भवति। अतः नास्ति काठिन्यम्। अवगतवन्तः? अस्तु, चलामः अग्रे। सूत्रमस्ति वावसाने। पदच्छेदः वा अवसाने, अर्थात् अवसाने झलां चरो वा। अर्थात् अवसाने अर्थात् अन्ते झलां चरः वा। झल प्रत्याहारस्य वर्णानां स्थाने चर प्रत्याहारस्य वर्णः आगच्छति। परं कथमागच्छति? तु वा। वा अर्थात् विकल्पेन आगच्छति।
विकल्पेन इत्युक्ते किम्? एकत्र आगच्छति, अपरत्र न आगच्छति, तो सिद्धिद्वयं भवति। यत्र अस्य सूत्रस्य प्रयोगः जायते तत्र सिद्धिद्वयं भवति। एकस्याः एव सिद्धेः रूपद्वयं भवति इति। इदं सूत्रं चर्त्व इति कार्यं करोति। चर्त्व इत्युक्ते किं? झल प्रत्याहारस्य वर्णानां स्थाने चर प्रत्याहारस्य वर्णः आगच्छति। तो सूत्रस्य कार्यं स्पष्टमस्ति। अवसाने झल प्रत्याहारस्य यः वर्णः अस्ति तस्य स्थाने चर प्रत्याहारस्य वर्णः आगच्छति अनेन सूत्रेण। अवसानसंज्ञकस्य वर्णस्य स्थाने एव आगच्छति। स्मरन्तु भवन्तः, अवसान अर्थात् अवसानसंज्ञा, अवसानसंज्ञकस्य वर्णस्य स्थाने एव यः वर्णः अन्तिमवर्णः अस्ति तस्य झल् प्रत्याहारस्य वर्णस्य स्थाने विकल्पेन चर् प्रत्याहारस्य वर्णः आगच्छति अनेन सूत्रेण। अधुना सिद्धिं पठामः। सिद्धिः अस्ति रामात्। रामशब्दस्य प्रातिपदिकसंज्ञा केन सूत्रेण भवति? वदन्तु भवन्तः। उत्तमम्। अर्थवद् धातुरप्रत्ययः प्रातिपदिकम् अनेन सूत्रेण एव भवति। अधुना स्वौजस् इत्यादि सूत्रेण पञ्चम्या एकवचनस्य विवक्षायां ङसि प्रत्यये रामधन् ङसि इति स्थितौ टा ङसि ङसामिनात् स्याः इति सूत्रेण ङसि स्थाने आत् आदेशे कृते। पूर्वमेव पठितवन्तः भवन्तः रामधन् आत् इति स्थितौ अकः सवर्णे दीर्घः। सूत्रेण सवर्णदीर्घे एकादेशे कृते। एकादेशे अर्थात् राम इत्यस्य मकारोत्तरः यः अकारः अस्ति, आत् इत्यस्य आकारः अस्ति, तु अ धन् आ इत्यनयोः स्थाने आकारे एकादेशे कृते रामात् इति स्थितौ। झलां जशोन्ते इति सूत्रेण तकारस्य स्थाने जष्ट्वे दकारे कृते प्रथमवर्णस्य स्थाने तृतीयवर्णः आगच्छति। जष्ट्वे तु तकारस्य स्थाने दकारे कृते। झलां झल् प्रत्याहारस्य वर्णस्य स्थाने जशः जश् प्रत्याहारस्य वर्णः आगच्छति, परं कुत्र? अन्ते। तु अत्र तकारः अन्तिमवर्णः अस्ति, अत एव झलां जशोन्ते सूत्रेण तकारस्य स्थाने दकारे कृते जष्ट्वे कृते रामाद् इति स्थितौ। अधुना वावसाने। वावसाने इति सूत्रेण विकल्पेन पुनः दकारस्य स्थाने तकारे कृते। अत्र रामाद् स्थितिः अस्ति, अन्तिमवर्णः दकारः, तु अवसानसंज्ञकवर्णः अस्ति, अत एव वावसाने सूत्रेण विकल्पेन पुनः दकारस्य तकारे कृते रामात् इति रूपं सिद्धम्। अधुना भवतां मनसि जिज्ञासा अपि उत्पन्ना भवितुम् अर्हति यत् यदि रामात् एव सिद्धिः निर्मेया अस्ति तर्हि कथमत्र जष्ट्वकृतं? तो उत्तरमस्ति यस्य सूत्रस्य यत्र अधिकारः अस्ति तत् सूत्रं तत्र कार्यं करोति एव। अत एव पूर्वं जष्ट्वे अनन्तरं चर्त्वे। तु रूपद्वयमस्ति, रामात् रामाद्वा। यत्र वावसाने सूत्रस्य कार्यं भवति तत्र रामात् रूपं भवति, यत्र च वावसाने सूत्रस्य कार्यं न भवति तत्र रामाद् इति रूपं सिद्धम्। अस्तु, अवगतवन्तः? आम्। रामस्य, रामशब्दस्य प्रातिपदिकसंज्ञा स्वौजसूत्रेण षष्ठीविभक्तेः एकवचनस्य स्थाने ङस् प्रत्यये कृते रामधन् ङस्। अधुना पुनः तस्य एव सूत्रस्य प्रयोगः टा ङसि ङसामिनात् स्याः इति सूत्रेण ङस् इत्यस्य स्थाने स्य आदेशे कृते राम धनस्य वर्णसम्मेलनेन रामस्य इति रूपं सिद्धम्। अतीव सरलमस्ति। सूत्रमस्ति ओसि च। ओसि च वृत्तिः अतोङ्गस्यैकारः रामयोः। अर्थात् अतः अङ्गस्य। अतः इति किम्? अदन्तस्य। पञ्चम्यन्तः वर्तते। अदन्तस्य अङ्गस्य स्थाने एकारः आदेशः भवति। अर्थात् अदन्तस्य अङ्गस्य अन्तिमवर्णः अकारः एव, स्पष्टमस्ति। तस्य अकारस्य स्थाने ओसि च सूत्रेण एकारः आदेशः भवति। स्थितिः एवं भवति। अकारः अस्ति,
अदन्तङ्गस्य अकारः अस्ति, अनन्तरम् ओस् प्रत्ययः अस्ति, तर्हि अकारस्य स्थाने एकारः भवति। सिद्धिः अस्ति रामयोः। सरलमस्ति। रामशब्दस्य प्रातिपदिकसंज्ञा सौजसूत्रेण षष्ठ्याः द्विवचनस्य विवक्षायाम् ओस् प्रत्यये कृते रामधन ओस् इति स्थितौ अलोन्त्यस्य इति सूत्रसहकारेण ओसि च इति सूत्रेण राम इत्यस्य अकारस्य स्थाने एत्वे कृते स्थितिः भवति रामे धन ओस्। अकारस्य स्थाने एव ओसि च सूत्रेण एकारः भवति, तु रामे धन ओस्। अधुना एचो यवायावः सूत्रेण एकारस्य स्थाने अय आदेशे कृते इदं सूत्रं किं करोति? इदं सूत्रं करोति एचः स्थाने अय अव आय आव आदेशम्। एचः इति किम्? एचः तु एच् अत्र प्रत्याहारः अस्ति। ए ओ ऐ औ चत्वारः वर्णाः सन्ति, तेषां स्थाने अय अव आय आव आदेशः भवति। अत्र एकारः अस्ति, अतः एकारस्य स्थाने एचो यवायावः सूत्रेण अय आदेशे कृते राम अय ओस्। सकारस्य रुत्वे विसर्गे च कृते वर्णसम्मेलनेन रामयोः इति रूपं सिद्धम्। अवगतं? पुनः एकवारं पठामः। रामस्य प्रातिपदिकसंज्ञा सौजसूत्रेण षष्ठ्याः द्विवचनस्य विवक्षायाम् ओस् प्रत्यये रामधन ओस् इति स्थितौ अलोन्त्यस्य इति सूत्रसहकारेण ओसि च इति सूत्रेण अकारस्य स्थाने एत्वे कृते तु रामे धन ओस्। एचो यवायावः सूत्रेण एकारस्य स्थाने अय आदेशे राम, अधुना राम हलन्तः अस्ति, राम अय ओस्। वर्णसम्मेलनं कुर्मः। रामयोस् इति भवति, तत्र सकारस्य रुत्वे विसर्गे च कृते रामयोः इति रूपं सिद्धम्। अग्रिमसूत्रमस्ति ह्रस्वनद्यापो नुट्। ह्रस्वनद्यापो नुट् पदच्छेदः अस्ति। ह्रस्व नदी आपः नुट्। पदच्छेदेनापि स्पष्टमस्ति। वृत्तिः अस्ति ह्रस्वान्तान्नद्यन्ताद् आबन्ताच्चाङ्गात् परस्यामो नुडागमः। अर्थात् ह्रस्वन्तात् नद्यन्तात् आबन्ताच्च अङ्गात्। अङ्गः कीदृशः अस्ति? ह्रस्वान्तः, पुनश्च नद्यन्तः, पुनश्च आबन्तः। यदि अङ्गः ह्रस्वान्तः अस्ति, नद्यन्तः अस्ति, आबन्तः अस्ति, तर्हि तदनन्तरं यदि आम् प्रत्ययः अस्ति, आम् प्रत्ययः षष्ठीविभक्तेः बहुवचने आगच्छति। तो यदि आम् प्रत्ययः अस्ति तर्हि आम् प्रत्ययस्य अवयवः नुट् भवति, अर्थात् नुट् इत्यस्य आगमः जायते। तो स्पष्टमस्ति ह्रस्वान्त नद्यन्त तथा आबन्त अंग से परे आम को नुट का आगम होता है। तो अंगः कीदृशः? यदि अंगः ह्रस्वान्तः, ह्रस्वान्तस्य तात्पर्यं यदि अन्तिमवर्णः अंगस्य ह्रस्ववर्णः अस्ति। भवन्तः जानन्ति एव ह्रस्ववर्णाः के सन्ति? अ इ उ ऋ लृ। यदि अन्तिमवर्णः एषु कश्चिदस्ति तर्हि अनन्तरम् आम् अस्ति तर्हि नोडागमः भवति। यदि अंग नद्यन्तः अस्ति, नद्यन्तस्य तात्पर्यमस्ति नदीसंज्ञकः अस्ति, अन्तिमवर्णः नदीसंज्ञकः। नदीसंज्ञा भवति युस्त्राख्यौ नदीसूत्रेण दीर्घईकारान्तस्य ईदन्तस्य ऊदन्तस्य नित्यस्त्रीलिङ्गशब्दस्य। अर्थात् यः शब्दः ईदन्तः दीर्घईकारान्तः, ऊदन्तः दीर्घ ऊकारान्तः तथा नित्यस्त्रीलिङ्गः अस्ति, तस्य नदीसंज्ञा भवति। तो यदि अङ्गः नद्यन्तः अस्ति तर्हि पुनश्च आबन्तः। यदि अङ्गः आबन्त अर्थात् टाप् डाप् चाप् प्रत्ययान्तः अस्ति तर्हि आम् प्रत्ययः यः वर्तते तस्य अवयवः नुट् भवति, अर्थात् नुडागमः भवति। अधुना स्पष्टमस्ति? भवन्तः अवगतवन्तः? सिद्धिं अग्रिमसूत्रमस्ति नामि। वृत्तिः अस्ति अजन्ताङ्गस्य दीर्घः। रामाणां रामे रामयोः सुपि एत्वे कृते, अर्थात् अजन्ताङ्गस्य दीर्घः। यह अङ्गः अजन्तः अस्ति, अर्थात् अन्तिमवर्णः यदि अच् अर्थात्
स्वरः अस्ति तस्य नामिसूत्रेण दीर्घः भवति, तस्य दीर्घः जायते, परन्तु स च दीर्घः कदा भवति? नामि परे। यदि अङ्गात् परे नामि अस्ति, नाम अस्ति, तर्हि तस्य दीर्घः भवति। अजन्तांग को दीर्घ हो नाम परे होने पर। सिद्धिं पठामः। रामाणां, राम शब्दस्य पूर्ववत् एव अर्थवद धातुरप्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिक संज्ञायां सोजस् इत्यनेन षष्ठी बहुवचनयां प्रत्यये कृते रामधन आम् इति स्थितौ यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गं सूत्रेण राम इत्यस्य अंगसंज्ञायां सर्वत्र भवति। ह्रस्वनद्यापो नुट् इति सूत्रेण नुडागमे कृते। कथमत्र नुडागमः? अत्र रामशब्दः अस्ति, अजन्त् अन्तिमवर्णः अकारः अस्ति, अनन्तरं परे आम् अपि अस्ति, अत एव ह्रस्वनद्यापो नुट् सूत्रेण ह्रस्वान्तात् नुडागमः अत्र जातः। राम नुट् आम् इति स्थितौ नुट् इत्यस्य अनुबन्धलोपे अत्र ट इत्यस्य हलन्त्यम् इत्यनेन इत्संज्ञायाम् उ इत्यस्य उपदेशे जन्मनासिक इत्यनेन इत्संज्ञायाम् उभयोरपि तस्य लोपः इति सूत्रेण लोपे कृते राम न आम् इति स्थितौ नामि सूत्रेण मकारोत्तरस्य अकारस्य दीर्घे कृते। न आम् उभयोः सम्मेलनेन नाम भवति, परतः नाम अस्ति, पुनश्च राम इत्यस्य अन्तिमवर्णः स्वरः अस्ति, अत एव अकारस्य दीर्घे आकारे कृते रामानाम् इति स्थितौ अट्कुप्पाङ्गं व्यवायेपि इति सूत्रेण नकारस्य स्थाने णत्वे कृते रामाणाम् इति रूपं सिद्धम्। स्पष्टमस्ति? प्रातिपदिक संज्ञा सोजस् इत्यनेन षष्ठी बहुवचने आम् प्रत्यये कृते राम धन आम् यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गं सूत्रेण राम इत्यस्य अंगसंज्ञायां रसनद्यापो नुट् इत्यनेन नुडागमे कृते राम नुट् आम्। अनुबन्धलोपे राम न आम्। राम नाम अपि लिखितुं शक्नुमः। नामि इत्यनेन मकारोत्तरस्य अकारस्य दीर्घे कृते रामानाम् अट्कुप्पाङ्गं व्यवायेपि इत्यनेन नकारस्य स्थाने णत्वे कृते रामाणाम् इति रूपं सिद्धम्। रामे प्रातिपदिक संज्ञा रामशब्दस्य सोजस् इत्यनेन सप्तम्या एकवचने ङि प्रत्यये कृते रामधन ङि इति स्थितौ अनुबन्धलोपे रामधन इ। अत्र ङि प्रत्यये ङकारस्य संज्ञा केन सूत्रेण भवति? अधुना एव अस्माभिः पठितमस्ति अस्मिन्नेव प्रकरणे रषक्वतद्धिते सूत्रेण भवति। अत एव रामधन इति इ इति स्थितौ आद्गुणः इति सूत्रेण अधन इ इत्यनयोः स्थाने गुणैकादेशे ए कृते रामे इति रूपं सिद्धम्। रामशब्दस्य प्रातिपदिक संज्ञा सोजस् इत्यनेन सप्तम्या एकवचने ङि प्रत्यये कृते अनुबन्धलोपे रामधन इ इति स्थितौ आद्गुणः इति सूत्रेण अधन इ इत्यनयोः स्थाने गुणैकादेशे ए कृते रामे इति रूपं सिद्धम्। अग्रिमसूत्रमस्ति अस्माकं पार्श्वे आदेशप्रत्यययोः। इणुकुभ्यां परस्य अपदान्तस्य आदेशः प्रत्ययावयवः च सस्तस्य मूर्धन्यादेशः ईषद्बिभ्रतस्य सस्य तादृश एव शः रामेषु एवं कृष्णादयो प्यदन्ताः। अर्थात इण कुभ्यां परस्य अपदान्तस्य आदेशः। इण कुभ्यां कु इति कवर्ग है। इण प्रत्याहारस्य वर्णानन्तरम् अथवा कवर्गस्य वर्णानन्तरं यदि सकारः अस्ति स च सकारः अपदान्तस्य आदेशः अथवा प्रत्ययस्य अवयवः तर्हि तस्य स्थाने मूर्धन्यादेशः भवति। सकारस्य स्थाने मूर्धन्यादेशः षकारः एव भवति। ईषद्विवृतस्य सस्य तादृश एव शः अर्थात् सकारस्य पुनश्च षकारस्य एव ईषद्विवृत् साम्यमस्ति। तो इण तथा कवर्ग से परे जो अपदांत आदेशभूत से अथवा प्रत्यय का अवयवभूत से उसके स्थान पर मूर्धन्य श आदेश होता है। स्थिति एवं भवति। इण इ उ रील री ए ओ ऐ औ ह य व र ल एते वर्णाः सन्ति, स्मरन्तु भवन्तः। अत्र
लण् इति सूत्रस्य णकारपर्यन्तम् इण प्रत्याहारः वर्तते। कवर्गः अस्ति क ख ग घ ङ, एभ्यां परे यदि अपदान्तादेशभूतः सकारः अथवा प्रत्ययस्य अवयवः सकारः अस्ति, यथा सुप् प्रत्ययस्य अवयवः सकारः अस्ति, तर्हि तस्य सकारस्य स्थाने मूर्धन्यः शकारः जायते। अवगतवन्तः भवन्तः? सिद्धिः अस्ति रामेषु। रामशब्दस्य प्रातिपदिकसंज्ञा सोजसित्यनेन सप्तमी बहुवचने सुप् प्रत्यये कृते अनुबन्धलोपे रामधन् सु। बहुवचने झल्येत् इति सूत्रेण राम इत्यस्य अकारस्य स्थाने एकारे कृते रामे धनसु इति स्थितौ बहुवचनस्य सुप्रत्ययः अस्ति न, अत एव एकारे कृते। आदेशप्रत्यययोः इति सूत्रेण सकारस्य स्थाने षकारे कृते रामेषु इति रूपं सिद्धम्। अवगतवन्तः छात्राः? अद्य वयम् एतावत्पर्यन्तम् एव अध्ययनं कुर्मः। पुनः मिलामः। भवन्तः गृहे कार्यमपि कुर्वन्तु, सिद्धीनां लेखनं कुर्वन्तु, सूत्राणाम् अध्ययनं कुर्वन्तु। पुनर्मिलामः। तावत् शुभमस्तु।